श्री गणेशाय नमः। अथ श्री शनि अष्टोत्तर शतनाम स्तोत्र। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः। सौम्याय सुरवन्द्याय सुरलोकविहारिणे सुखासनोपविष्टाय सुन्दराय नमो नमः। घनाय घनरूपाय घनाभरणधारिणे घनसारविलेपाय खद्योताय नमो नमः। मन्दाय मन्दचेष्टाय महनीय गुणात्मने मर्त्यपावनपादाय महेशाय नमो नमः। छायापुत्राय शर्वाय शरतूणीरधारिणे चरस्थिरस्वभावाय चञ्चलाय नमो नमः। नीलवर्णाय नित्याय नीलाञ्जननिभाय च नीलाम्बरविभूषाय निश्चलाय नमो नमः। वेद्याय विधिरूपाय विरोधाधारभूमये भेदास्पदस्वभावाय वज्रदेहाय ते नमः। वैराग्यदाय वीराय वीतरोगभयाय च विपत्परम्परेशाय विश्ववन्द्याय ते नमः। गृध्नवाहाय गूढाय कूर्माङ्गाय कुरूपिणे कुत्सिताय गुणाढ्याय गोचराय नमो नमः। अविद्यामूलनाशाय विद्याविद्यास्वरूपिणे आयुष्यकारणायापत् उद्धर्त्रे च नमो नमः। विष्णुभक्ताय वशिने विविधागमवेदिने विधिस्तुत्याय वन्द्याय विरूपाक्षाय ते नमः। वरिष्ठाय गरिष्ठाय वज्राङ्कुशधराय च वरदाभयहस्ताय वामनाय नमो नमः। ज्येष्ठापत्नीसमेताय श्रेष्ठाय मितभाषिणे कष्टौघनाशकर्याय पुष्टिदाय नमो नमः। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे भानुपुत्राय भव्याय पावनाय नमो नमः। धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने वशीकृतजनेशाय पशूनां पतये नमः। खेचराय खगेशाय घननीलाम्बराय च काठिन्यमानसायार्य गणस्तुत्याय ते नमः। नीलच्छत्राय नित्याय निर्गुणाय गुणात्मने निरामयाय निन्द्याय वन्दनीयाय ते नमः। धीराय दिव्यदेहाय दीनार्तिहरणाय च दैन्यनाशकरायार्य जनगण्याय ते नमः। क्रूराय क्रूरचेष्टाय कामक्रोधकराय च कलत्रपुत्रशत्रुत्व कारणाय नमो नमः। परिपोषितभक्ताय परभीतिहराय च भक्तसङ्घमनोभीष्ट फलदाय नमो नमः। इत्थं शनैश्चरायेदं नाम्नाम् अष्टोत्तरं शतं प्रत्यहं प्रजपन्मर्त्यो दीर्घमायुर्वाप्नुयात्। श्रीशनिदेवार्पणमस्तु। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः। सौम्याय सुरवन्द्याय सुरलोकविहारिणे सुखासनोपविष्टाय सुन्दराय नमो नमः। घनाय घनरूपाय घनाभरणधारिणे घनसारविलेपाय खद्योताय नमो नमः। मन्दाय मन्दचेष्टाय। महनीय गुणात्मने मर्त्यपावनपादाय महेशाय नमो नमः। छायापुत्राय शर्वाय शरतूणीरधारिणे चरस्थिरस्वभावाय चञ्चलाय नमो नमः। नीलवर्णाय नित्याय नीलाञ्जननिभाय च नीलाम्बरविभूषाय निश्चलाय नमो नमः। वेद्याय विधिरूपाय विरोधाधारभूमये भेदास्पदस्वभावाय वज्रदेहाय ते नमः। वैराग्यदाय वीराय वीतरोगभयाय च विपत्परम्परेशाय विश्ववन्द्याय ते नमः। गृध्नवाहाय गूढाय कूर्माङ्गाय कुरूपिणे कुत्सिताय गुणाढ्याय गोचराय नमो नमः। अविद्यामूलनाशाय विद्याविद्यास्वरूपिणे आयुष्यकारणायापत् उद्धर्त्रे च नमो नमः। विष्णुभक्ताय वशिने विविधागमवेदिने विधिस्तुत्याय वन्द्याय विरूपाक्षाय ते नमः। वरिष्ठाय गरिष्ठाय वज्राङ्कुशधराय च वरदाभयहस्ताय वामनाय नमो नमः। ज्येष्ठापत्नीसमेताय श्रेष्ठाय मितभाषिणे कष्टौघनाशकर्याय पुष्टिदाय नमो नमः। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे भानुपुत्राय भव्याय पावनाय नमो नमः। धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने वशीकृतजनेशाय पशूनां पतये नमः। खेचराय खगेशाय घननीलाम्बराय च काठिन्यमानसायार्य गणस्तुत्याय ते नमः। नीलच्छत्राय नित्याय निर्गुणाय गुणात्मने निरामयाय निन्द्याय वन्दनीयाय ते नमः। धीराय दिव्यदेहाय दीनार्तिहरणाय च दैन्यनाशकरायार्य जनगण्याय ते नमः। क्रूराय क्रूरचेष्टाय कामक्रोधकराय च कलत्रपुत्रशत्रुत्व कारणाय नमो नमः। परिपोषितभक्ताय परभीतिहराय च भक्तसङ्घमनोभीष्ट फलदाय नमो नमः। इत्थं शनैश्चरायेदं नाम्नाम् अष्टोत्तरं शतं प्रत्यहं प्रजपन्मर्त्यो दीर्घमायुर्वाप्नुयात्। श्रीशनिदेवार्पणमस्तु। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः। सौम्याय सुरवन्द्याय सुरलोकविहारिणे सुखासनोपविष्टाय सुन्दराय नमो नमः। घनाय घनरूपाय घनाभरणधारिणे घनसारविलेपाय खद्योताय नमो नमः। मन्दाय मन्दचेष्टाय महनीय गुणात्मने मर्त्यपावनपादाय महेशाय नमो नमः। छायापुत्राय शर्वाय शरतूणीरधारिणे चरस्थिरस्वभावाय चञ्चलाय नमो नमः। नीलवर्णाय नित्याय नीलाञ्जननिभाय च नीलाम्बरविभूषाय निश्चलाय नमो नमः। वेद्याय विधिरूपाय विरोधाधारभूमये भेदास्पदस्वभावाय वज्रदेहाय ते नमः। वैराग्यदाय वीराय वीतरोगभयाय च विपत्परम्परेशाय विश्ववन्द्याय ते नमः। गृध्नवाहाय गूढाय कूर्माङ्गाय कुरूपिणे कुत्सिताय गुणाढ्याय गोचराय नमो नमः। अविद्यामूलनाशाय विद्याविद्यास्वरूपिणे आयुष्यकारणायापत् उद्धर्त्रे च नमो नमः। विष्णुभक्ताय वशिने विविधागमवेदिने विधिस्तुत्याय वन्द्याय विरूपाक्षाय ते नमः। वरिष्ठाय गरिष्ठाय वज्राङ्कुशधराय च वरदाभयहस्ताय वामनाय नमो नमः। ज्येष्ठापत्नीसमेताय श्रेष्ठाय मितभाषिणे कष्टौघनाशकर्याय पुष्टिदाय नमो नमः। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे भानुपुत्राय भव्याय पावनाय नमो नमः। धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने वशीकृतजनेशाय पशूनां पतये नमः। खेचराय खगेशाय घननीलाम्बराय च काठिन्यमानसायार्य गणस्तुत्याय ते नमः। नीलच्छत्राय नित्याय निर्गुणाय गुणात्मने निरामयाय निन्द्याय वन्दनीयाय ते नमः। धीराय दिव्यदेहाय दीनार्तिहरणाय च दैन्यनाशकरायार्य जनगण्याय ते नमः। क्रूराय क्रूरचेष्टाय कामक्रोधकराय च कलत्रपुत्रशत्रुत्व कारणाय नमो नमः। परिपोषितभक्ताय परभीतिहराय च भक्तसङ्घमनोभीष्ट फलदाय नमो नमः। इत्थं शनैश्चरायेदं नाम्नाम् अष्टोत्तरं शतं प्रत्यहं प्रजपन्मर्त्यो दीर्घमायुर्वाप्नुयात्। श्रीशनिदेवार्पणमस्तु। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः। सौम्याय सुरवन्द्याय सुरलोकविहारिणे सुखासनोपविष्टाय सुन्दराय नमो नमः। घनाय घनरूपाय घनाभरणधारिणे घनसारविलेपाय खद्योताय नमो नमः। मन्दाय मन्दचेष्टाय महनीयगुणात्मने मर्त्यपावनपादाय महेशाय नमो नमः। छायापुत्राय शर्वाय शरतूणीरधारिणे चरस्थिरस्वभावाय चञ्चलाय नमो नमः। नीलवर्णाय नित्याय नीलाञ्जननिभाय च नीलाम्बरविभूषाय निश्चलाय नमो नमः। वेद्याय विधिरूपाय विरोधाधारभूमये भेदास्पदस्वभावाय वज्रदेहाय ते नमः। वैराग्यदाय वीराय वीतरोगभयाय च विपत्परम्परेशाय विश्ववन्द्याय ते नमः। गृध्नवाहाय गूढाय कूर्माङ्गाय कुरूपिणे कुत्सिताय गुणाढ्याय गोचराय नमो नमः। अविद्यामूलनाशाय विद्याविद्यास्वरूपिणे आयुष्यकारणायापत् उद्धर्त्रे च नमो नमः। विष्णुभक्ताय वशिने विविधागमवेदिने विधिस्तुत्याय वन्द्याय विरूपाक्षाय ते नमः। वरिष्ठाय गरिष्ठाय वज्राङ्कुशधराय च वरदाभयहस्ताय वामनाय नमो नमः। ज्येष्ठापत्नीसमेताय श्रेष्ठाय मितभाषिणे कष्टौघनाशकर्याय पुष्टिदाय नमो नमः। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे भानुपुत्राय भव्याय पावनाय नमो नमः। धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने वशीकृतजनेशाय पशूनां पतये नमः। खेचराय खगेशाय घननीलाम्बराय च काठिन्यमानसायार्य गणस्तुत्याय ते नमः। नीलच्छत्राय नित्याय निर्गुणाय गुणात्मने निरामयाय निन्द्याय वन्दनीयाय ते नमः। धीराय दिव्यदेहाय दीनार्तिहरणाय च दैन्यनाशकरायार्य जनगण्याय ते नमः। क्रूराय क्रूरचेष्टाय कामक्रोधकराय च कलत्रपुत्रशत्रुत्व कारणाय नमो नमः। परिपोषितभक्ताय परभीतिहराय च भक्तसङ्घमनोभीष्ट फलदाय नमो नमः। इत्थं शनैश्चरायेदं नाम्नाम् अष्टोत्तरं शतं प्रत्यहं प्रजपन्मर्त्यो दीर्घमायुर्वाप्नुयात्। श्रीशनिदेवार्पणमस्तु। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः। सौम्याय सुरवन्द्याय सुरलोकविहारिणे सुखासनोपविष्टाय सुन्दराय नमो नमः। घनाय घनरूपाय घनाभरणधारिणे घनसारविलेपाय खद्योताय नमो नमः। मन्दाय मन्दचेष्टाय महनीय गुणात्मने मर्त्यपावनपादाय महेशाय नमो नमः। छायापुत्राय शर्वाय शरतूणीरधारिणे चरस्थिरस्वभावाय चञ्चलाय नमो नमः। नीलवर्णाय नित्याय नीलाञ्जननिभाय च नीलाम्बरविभूषाय निश्चलाय नमो नमः। वेद्याय विधिरूपाय विरोधाधारभूमये भेदास्पदस्वभावाय वज्रदेहाय ते नमः। वैराग्यदाय वीराय वीतरोगभयाय च विपत्परम्परेशाय विश्ववन्द्याय ते नमः। गृध्नवाहाय गूढाय कूर्माङ्गाय कुरूपिणे कुत्सिताय गुणाढ्याय गोचराय नमो नमः। अविद्यामूलनाशाय विद्याविद्यास्वरूपिणे आयुष्यकारणायापत् उद्धर्त्रे च नमो नमः। विष्णुभक्ताय वशिने विविधागमवेदिने विधिस्तुत्याय वन्द्याय विरूपाक्षाय ते नमः। वरिष्ठाय गरिष्ठाय वज्राङ्कुशधराय च वरदाभयहस्ताय वामनाय नमो नमः। ज्येष्ठापत्नीसमेताय श्रेष्ठाय मितभाषिणे कष्टौघनाशकर्याय पुष्टिदाय नमो नमः। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे भानुपुत्राय भव्याय पावनाय नमो नमः। धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने। वशीकृतजनेशाय पशूनां पतये नमः। खेचराय खगेशाय घननीलाम्बराय च काठिन्यमानसायार्य गणस्तुत्याय ते नमः। नीलच्छत्राय नित्याय निर्गुणाय गुणात्मने निरामयाय निन्द्याय वन्दनीयाय ते नमः। धीराय दिव्यदेहाय दीनार्तिहरणाय च दैन्यनाशकरायार्य जनगण्याय ते नमः। क्रूराय क्रूरचेष्टाय कामक्रोधकराय च कलत्रपुत्रशत्रुत्व कारणाय नमो नमः। परिपोषितभक्ताय परभीतिहराय च भक्तसङ्घमनोभीष्ट फलदाय नमो नमः। इत्थं शनैश्चरायेदं नाम्नाम् अष्टोत्तरं शतं प्रत्यहं प्रजपन्मर्त्यो दीर्घमायुर्वाप्नुयात्। श्रीशनिदेवार्पणमस्तु। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः। सौम्याय सुरवन्द्याय सुरलोकविहारिणे सुखासनोपविष्टाय सुन्दराय नमो नमः। घनाय घनरूपाय घनाभरणधारिणे घनसारविलेपाय खद्योताय नमो नमः। मन्दाय मन्दचेष्टाय महनीय गुणात्मने मर्त्यपावनपादाय महेशाय नमो नमः। छायापुत्राय शर्वाय शरतूणीरधारिणे चरस्थिरस्वभावाय चञ्चलाय नमो नमः। नीलवर्णाय नित्याय नीलाञ्जननिभाय च नीलाम्बरविभूषाय निश्चलाय नमो नमः। वेद्याय विधिरूपाय विरोधाधारभूमये भेदास्पदस्वभावाय वज्रदेहाय ते नमः। वैराग्यदाय वीराय वीतरोगभयाय च विपत्परम्परेशाय विश्ववन्द्याय ते नमः। गृध्नवाहाय गूढाय कूर्माङ्गाय कुरूपिणे कुत्सिताय गुणाढ्याय गोचराय नमो नमः। अविद्यामूलनाशाय विद्याविद्यास्वरूपिणे आयुष्यकारणायापत् उद्धर्त्रे च नमो नमः। विष्णुभक्ताय वशिने विविधागमवेदिने विधिस्तुत्याय वन्द्याय विरूपाक्षाय ते नमः। वरिष्ठाय गरिष्ठाय वज्राङ्कुशधराय च वरदाभयहस्ताय वामनाय नमो नमः। ज्येष्ठापत्नीसमेताय श्रेष्ठाय मितभाषिणे कष्टौघनाशकर्याय पुष्टिदाय नमो नमः। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे भानुपुत्राय भव्याय पावनाय नमो नमः। धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने वशीकृतजनेशाय पशूनां पतये नमः। खेचराय खगेशाय घननीलाम्बराय च काठिन्यमानसायार्य गणस्तुत्याय ते नमः। नीलच्छत्राय नित्याय निर्गुणाय गुणात्मने निरामयाय निन्द्याय वन्दनीयाय ते नमः। धीराय दिव्यदेहाय दीनार्तिहरणाय च दैन्यनाशकरायार्य जनगण्याय ते नमः। क्रूराय क्रूरचेष्टाय कामक्रोधकराय च। कलत्रपुत्रशत्रुत्व कारणाय नमो नमः। परिपोषितभक्ताय परभीतिहराय च भक्तसङ्घमनोभीष्ट फलदाय नमो नमः। इत्थं शनैश्चरायेदं नाम्नाम् अष्टोत्तरं शतं प्रत्यहं प्रजपन्मर्त्यो दीर्घमायुर्वाप्नुयात्। श्री शनिदेवार्पणमस्तु। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः। सौम्याय सुरवन्द्याय सुरलोकविहारिणे सुखासनोपविष्टाय सुन्दराय नमो नमः। घनाय घनरूपाय घनाभरणधारिणे घनसारविलेपाय खद्योताय नमो नमः। मन्दाय मन्दचेष्टाय महनीय गुणात्मने मर्त्यपावनपादाय महेशाय नमो नमः। छायापुत्राय शर्वाय शरतूणीरधारिणे चरस्थिरस्वभावाय चञ्चलाय नमो नमः। नीलवर्णाय नित्याय नीलाञ्जननिभाय च नीलाम्बरविभूषाय निश्चलाय नमो नमः। वेद्याय विधिरूपाय विरोधाधारभूमये भेदास्पदस्वभावाय वज्रदेहाय ते नमः। वैराग्यदाय वीराय वीतरोगभयाय च विपत्परम्परेशाय विश्ववन्द्याय ते नमः। गृध्नवाहाय गूढाय कूर्माङ्गाय कुरूपिणे कुत्सिताय गुणाढ्याय गोचराय नमो नमः। अविद्यामूलनाशाय विद्याविद्यास्वरूपिणे आयुष्यकारणायापत् उद्धर्त्रे च नमो नमः। विष्णुभक्ताय वशिने विविधागमवेदिने विधिस्तुत्याय वन्द्याय विरूपाक्षाय ते नमः। वरिष्ठाय गरिष्ठाय वज्राङ्कुशधराय च वरदाभयहस्ताय वामनाय नमो नमः। ज्येष्ठापत्नीसमेताय श्रेष्ठाय मितभाषिणे कष्टौघनाशकर्याय पुष्टिदाय नमो नमः। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे भानुपुत्राय भव्याय पावनाय नमो नमः। धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने वशीकृतजनेशाय पशूनां पतये नमः। खेचराय खगेशाय घननीलाम्बराय च काठिन्यमानसायार्य गणस्तुत्याय ते नमः। नीलच्छत्राय नित्याय निर्गुणाय गुणात्मने निरामयाय निन्द्याय वन्दनीयाय ते नमः। धीराय दिव्यदेहाय दीनार्तिहरणाय च दैन्यनाशकरायार्य जनगण्याय ते नमः। क्रूराय क्रूरचेष्टाय कामक्रोधकराय च कलत्रपुत्रशत्रुत्व कारणाय नमो नमः। परिपोषितभक्ताय परभीतिहराय च भक्तसङ्घमनोभीष्ट फलदाय नमो नमः। इत्थं शनैश्चरायेदं नाम्नाम् अष्टोत्तरं शतं प्रत्यहं प्रजपन्मर्त्यो दीर्घमायुर्वाप्नुयात्। श्री शनिदेवार्पणमस्तु। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः। सौम्याय सुरवन्द्याय सुरलोकविहारिणे सुखासनोपविष्टाय सुन्दराय नमो नमः। घनाय घनरूपाय घनाभरणधारिणे घनसारविलेपाय खद्योताय नमो नमः। मन्दाय मन्दचेष्टाय महनीय गुणात्मने मर्त्यपावनपादाय महेशाय नमो नमः। छायापुत्राय शर्वाय शरतूणीरधारिणे चरस्थिरस्वभावाय चञ्चलाय नमो नमः। नीलवर्णाय नित्याय नीलाञ्जननिभाय च नीलाम्बरविभूषाय निश्चलाय नमो नमः। वेद्याय विधिरूपाय विरोधाधारभूमये भेदास्पदस्वभावाय वज्रदेहाय ते नमः। वैराग्यदाय वीराय वीतरोगभयाय च विपत्परम्परेशाय विश्ववन्द्याय ते नमः। गृध्नवाहाय गूढाय कूर्माङ्गाय कुरूपिणे कुत्सिताय गुणाढ्याय गोचराय नमो नमः। अविद्यामूलनाशाय विद्याविद्यास्वरूपिणे आयुष्यकारणायापत् उद्धर्त्रे च नमो नमः। विष्णुभक्ताय वशिने विविधागमवेदिने विधिस्तुत्याय वन्द्याय विरूपाक्षाय ते नमः। वरिष्ठाय गरिष्ठाय वज्राङ्कुशधराय च वरदाभयहस्ताय वामनाय नमो नमः। ज्येष्ठापत्नीसमेताय श्रेष्ठाय मितभाषिणे कष्टौघनाशकर्याय पुष्टिदाय नमो नमः। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे भानुपुत्राय भव्याय पावनाय नमो नमः। धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने वशीकृतजनेशाय पशूनां पतये नमः। खेचराय खगेशाय घननीलाम्बराय च काठिन्यमानसायार्य गणस्तुत्याय ते नमः। नीलच्छत्राय नित्याय निर्गुणाय गुणात्मने निरामयाय निन्द्याय वन्दनीयाय ते नमः। धीराय दिव्यदेहाय दीनार्तिहरणाय च दैन्यनाशकरायार्य जनगण्याय ते नमः। क्रूराय क्रूरचेष्टाय कामक्रोधकराय च कलत्रपुत्रशत्रुत्व कारणाय नमो नमः। परिपोषितभक्ताय परभीतिहराय च भक्तसङ्घमनोभीष्ट फलदाय नमो नमः। इत्थं शनैश्चरायेदं नाम्नाम् अष्टोत्तरं शतं प्रत्यहं प्रजपन्मर्त्यो दीर्घमायुर्वाप्नुयात्। श्रीशनिदेवार्पणमस्तु। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः। सौम्याय सुरवन्द्याय सुरलोकविहारिणे सुखासनोपविष्टाय सुन्दराय नमो नमः। घनाय घनरूपाय घनाभरणधारिणे घनसारविलेपाय खद्योताय नमो नमः। मन्दाय मन्दचेष्टाय महनीय गुणात्मने मर्त्यपावनपादाय महेशाय नमो नमः। छायापुत्राय शर्वाय शरतूणीरधारिणे चरस्थिरस्वभावाय चञ्चलाय नमो नमः। नीलवर्णाय नित्याय नीलाञ्जननिभाय च। नीलाम्बरविभूषाय निश्चलाय नमो नमः। वेद्याय विधिरूपाय विरोधाधारभूमये भेदास्पदस्वभावाय वज्रदेहाय ते नमः। वैराग्यदाय वीराय वीतरोगभयाय च विपत्परम्परेशाय विश्ववन्द्याय ते नमः। गृध्नवाहाय गूढाय कूर्माङ्गाय कुरूपिणे कुत्सिताय गुणाढ्याय गोचराय नमो नमः। अविद्यामूलनाशाय विद्याविद्यास्वरूपिणे आयुष्यकारणायापत् उद्धर्त्रे च नमो नमः। विष्णुभक्ताय वशिने विविधागमवेदिने विधिस्तुत्याय वन्द्याय विरूपाक्षाय ते नमः। वरिष्ठाय गरिष्ठाय वज्राङ्कुशधराय च वरदाभयहस्ताय वामनाय नमो नमः। ज्येष्ठापत्नीसमेताय श्रेष्ठाय मितभाषिणे कष्टौघनाशकर्याय पुष्टिदाय नमो नमः। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे भानुपुत्राय भव्याय पावनाय नमो नमः। धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने वशीकृतजनेशाय पशूनां पतये नमः। खेचराय खगेशाय घननीलाम्बराय च काठिन्यमानसायार्य गणस्तुत्याय ते नमः। नीलच्छत्राय नित्याय निर्गुणाय गुणात्मने निरामयाय निन्द्याय वन्दनीयाय ते नमः। धीराय दिव्यदेहाय दीनार्तिहरणाय च दैन्यनाशकरायार्य जनगण्याय ते नमः। क्रूराय क्रूरचेष्टाय कामक्रोधकराय च कलत्रपुत्रशत्रुत्व कारणाय नमो नमः। परिपोषितभक्ताय परभीतिहराय च भक्तसङ्घमनोभीष्ट फलदाय नमो नमः। इत्थं शनैश्चरायेदं नाम्नाम् अष्टोत्तरं शतं प्रत्यहं प्रजपन्मर्त्यो दीर्घमायुर्वाप्नुयात्। श्रीशनिदेवार्पणमस्तु। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः। सौम्याय सुरवन्द्याय सुरलोकविहारिणे सुखासनोपविष्टाय सुन्दराय नमो नमः। घनाय घनरूपाय घनाभरणधारिणे घनसारविलेपाय खद्योताय नमो नमः। मन्दाय मन्दचेष्टाय महनीय गुणात्मने मर्त्यपावनपादाय महेशाय नमो नमः। छायापुत्राय शर्वाय शरतूणीरधारिणे चरस्थिरस्वभावाय चञ्चलाय नमो नमः। नीलवर्णाय नित्याय नीलाञ्जननिभाय च नीलाम्बरविभूषाय निश्चलाय नमो नमः। वेद्याय विधिरूपाय विरोधाधारभूमये भेदास्पदस्वभावाय वज्रदेहाय ते नमः। वैराग्यदाय वीराय वीतरोगभयाय च विपत्परम्परेशाय विश्ववन्द्याय ते नमः। गृध्नवाहाय गूढाय कूर्माङ्गाय कुरूपिणे कुत्सिताय गुणाढ्याय गोचराय नमो नमः। अविद्यामूलनाशाय विद्याविद्यास्वरूपिणे आयुष्यकारणायापत् उद्धर्त्रे च नमो नमः। विष्णुभक्ताय वशिने विविधागमवेदिने विधिस्तुत्याय वन्द्याय विरूपाक्षाय ते नमः। वरिष्ठाय गरिष्ठाय वज्राङ्कुशधराय च वरदाभयहस्ताय वामनाय नमो नमः। ज्येष्ठापत्नीसमेताय श्रेष्ठाय मितभाषिणे कष्टौघनाशकर्याय पुष्टिदाय नमो नमः। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे भानुपुत्राय भव्याय पावनाय नमो नमः। धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने वशीकृतजनेशाय पशूनां पतये नमः। खेचराय खगेशाय घननीलाम्बराय च काठिन्यमानसायार्य गणस्तुत्याय ते नमः। नीलच्छत्राय नित्याय निर्गुणाय गुणात्मने निरामयाय निन्द्याय वन्दनीयाय ते नमः। धीराय दिव्यदेहाय दीनार्तिहरणाय च दैन्यनाशकरायार्य जनगण्याय ते नमः। क्रूराय क्रूरचेष्टाय कामक्रोधकराय च कलत्रपुत्रशत्रुत्व कारणाय नमो नमः। परिपोषितभक्ताय परभीतिहराय च भक्तसङ्घमनोभीष्ट फलदाय नमो नमः। इत्थं शनैश्चरायेदं नाम्नाम् अष्टोत्तरं शतं प्रत्यहं प्रजपन्मर्त्यो दीर्घमायुर्वाप्नुयात्। श्री शनिदेवार्पणमस्तु। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः। सौम्याय सुरवन्द्याय सुरलोकविहारिणे सुखासनोपविष्टाय सुन्दराय नमो नमः। घनाय घनरूपाय घनाभरणधारिणे घनसारविलेपाय खद्योताय नमो नमः। मन्दाय मन्दचेष्टाय महनीय गुणात्मने मर्त्यपावनपादाय महेशाय नमो नमः। छायापुत्राय शर्वाय शरतूणीरधारिणे चरस्थिरस्वभावाय चञ्चलाय नमो नमः। नीलवर्णाय नित्याय नीलाञ्जननिभाय च नीलाम्बरविभूषाय निश्चलाय नमो नमः। वेद्याय विधिरूपाय विरोधाधारभूमये भेदास्पदस्वभावाय वज्रदेहाय ते नमः। वैराग्यदाय वीराय वीतरोगभयाय च विपत्परम्परेशाय विश्ववन्द्याय ते नमः। गृध्नवाहाय गूढाय कूर्माङ्गाय कुरूपिणे कुत्सिताय गुणाढ्याय गोचराय नमो नमः। अविद्यामूलनाशाय विद्याविद्यास्वरूपिणे आयुष्यकारणायापत् उद्धर्त्रे च नमो नमः। विष्णुभक्ताय वशिने विविधागमवेदिने विधिस्तुत्याय वन्द्याय विरूपाक्षाय ते नमः। वरिष्ठाय गरिष्ठाय वज्राङ्कुशधराय च वरदाभयहस्ताय वामनाय नमो नमः। ज्येष्ठापत्नीसमेताय श्रेष्ठाय मितभाषिणे कष्टौघनाशकर्याय पुष्टिदाय नमो नमः। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भानवे। भानुपुत्राय भव्याय पावनाय नमो नमः। धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने वशीकृतजनेशाय पशूनां पतये नमः। खेचराय खगेशाय घननीलाम्बराय च काठिन्यमानसायार्य गणस्तुत्याय ते नमः। नीलच्छत्राय नित्याय निर्गुणाय गुणात्मने निरामयाय निन्द्याय वन्दनीयाय ते नमः। धीराय दिव्यदेहाय दीनार्तिहरणाय च दैन्यनाशकरायार्य जनगण्याय ते नमः। क्रूराय क्रूरचेष्टाय कामक्रोधकराय च कलत्रपुत्रशत्रुत्व कारणाय नमो नमः। परिपोषितभक्ताय परभीतिहराय च भक्तसङ्घमनोभीष्ट फलदाय नमो नमः। इत्थं शनैश्चरायेदं नाम्नाम् अष्टोत्तरं शतं प्रत्यहं प्रजपन्मर्त्यो दीर्घमायुर्वाप्नुयात्। श्री शनिदेवार्पणमस्तु।